वपानाढ्यमहावक्त्रे तथा त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। चाकदुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्यां च तत्चतुर्दश्याम् उपवासी नरोत्तमः संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृणुयाद् भक्त्या तव देवी समुद्भवं सर्वपापविनिर्मुक्तः परं निर्वाणमृच्छति। श्रीकामरूपेश्वरि भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्षस्तुतिपातनोत्सुके त्रयीमये।